हरि ओम जय श्रीमन्नारायण। श्रीविष्णो अष्टाविंशतिनामस्तोत्रम्। अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तदैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तदैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते इति श्रीकृष्णार्जुनसंवादे श्रीविष्णु अष्टाविंशतिनामस्तोत्रं सम्पूर्णम्।